ॐ अथ नवग्रहपीडाहरस्तोत्रम्। गृहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः। रोहिणीशसुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः। भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृत् वृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभोतारागृहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहा विशालाक्ष शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। अनेकरूपवर्णैश्च शतशोऽथ सहस्रदृक् उत्पातरूपो जगतां पीडां हरतु मे तमः। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखिः। ॐ इति श्रीब्रह्माण्डपुराणोक्त नवग्रह पीडाहरस्तोत्रम्।